జై శ్రీమన్నారాయణ ఫస్ట్ తెలుగు అండ్ దెన్ ఇన్ ఇంగ్లీష్ వాల్మీకి రామాయణంలోని అయోధ్యాకాండలోని 11వ సర్గ కైకేయి దశరథుణ్ణి రెండు వరాలు అడుగుతోంది ఇప్పుడు ఇన్ వాల్మీకి రామాయణం అయోధ్యాకాండ 11th సర్గ కైకేయి ఇస్ ఆస్కింగ్ ఫర్ టూ బూన్స్ ఫ్రమ్ దశరథ మహారాజు ओम अस्मद्गुरुभ्यो नमः ओम श्री रघुनंदन परब्रह्मणे नमः अथ श्रीमद्रामायणे अयोध्याकांडे एकादश सर्गः आपदामपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं धर्मात्मा सत्यसंधश्च रामो दासरथिर्यदि पौरुषे चाप्रतिद्वन्द्वः शरैनं जहि रावणिं तं मन्मथशरैर्विद्धं कामवेगवशानुगम् उवाच पृथिवीपालं कैकेयी दारुणं वचः तं मन्मथशरैर्विद्धं कामवेगवशानुगम् उवाच पृथिवीं पालं कैकेयी दारुणं वचः नास्ति विप्रकृता देवा केनचिन्नावमानिता अभिप्रायस्तु मे कश्चित्तमिच्छामि त्वया कृतं प्रतिज्ञां प्रतिजानीष्व यदि त्वं कर्तुमिच्छसि अध तद्व्याहरिष्यामि यदभिप्रार्थितं मया तामुवाच महातेजाः कैकेयी मीषदुस्मितः कामी हस्तेन संगृह्य मूर्धजेषु शुचिस्मिता अवलिप्तेन जानासी त्वत्त प्रियतमा मम मनुजो मनुजव्याघ्रात् रामादन्यो न विद्यते तेनाजय्येन मुख्येन राघवेन महात्मना सपेते जीवनार्हेण ब्रूहि यन्मनसेच्छसि यं मुहूर्तमुपमपश्यंस्तु न जीवेयमहं ध्रुवं तेन रामेण कैकेयी सपेते वचनक्रियाम् आत्मना वात्मजैश्चान्यैः वृणेयं मनुजर्षभं तेन रामेण कैकेयी सपेते वचनक्रियां भद्रे हृदयमप्येत धनुस्योद्धरस्वमे एतत् समीक्ष्य कैकेयी ब्रूहि यत् साधु मन्यसे बलमात्मनि जानन्ती न मां शङ्कितुमर्हसि करिष्यामि तव प्रीतिं सुकृतेनापि ते शपे सा तदर्थमना देवी तमभिप्रायमागतं निर्माध्यस्थ्याच्च हर्षाच्च बभाषे दुर्वचं वचः तेन वाक्येन संहृष्टा तमभिप्रायमागतं व्याजहार महाघोरमभ्यागतमिवान्तकं यथा क्रमेण सपसि परं मम ददासि च तच्छृण्वन्तु त्रयस्त्रिंशद्देवाः साग्निपुरोगमाः चन्द्रादित्यो नभश्चैव ग्रहा रात्र्यहनीदिशः जगच्च पृथिवी चेयं सगन्धर्वा स राक्षसा निशाचराणि भूतानि गृहेषु गृहदेवताः यानि चान्यानि भूतानि जानीयुर्भाषितं तव सत्यसन्धो महातेज धर्मज्ञस्सु समाहितः परं मम ददात्येषा तन्मे शृण्वन्तु देवताः इति देवी महेश्वासं परिगृह्याभिशस्य च ततः परमुवाचेदं वरदं काममोहितम् स्मर राजन् पुरावृत्तं तस्मिन् देवासुरेरणे तत्र चाच्या वयच्छत्रुः तव जीवितमन्तरा तत्र चापि मया देवायत्वं सनुभिरक्षितः जाग्रत्यायतमानायाः ततो मे प्राददवरौ तौ तु दत्तौ वरौ देवानिक्षेपो मृगयाम्यहम् तवैव पृथिवीपालसकाशे सत्यसङ्गर तत्प्रतिश्रुत्य धर्मेण न चेद्दास्यसि मे वरम् अद्यैव हि प्रहास्यामि जीवितं त्वद्विमानिता वाङ्मात्रेण तदा राजा कैकेय्या स्ववशे कृतः प्रचस्कन्दविनाशाय पाशं मृगैवात्मनः ततः परमुवाचेदं वरदं काममोहितम् वरौ यौ मे त्वया देवा तदा दत्तौ महीपते तौ तावत् अहमद्यैव वक्ष्यामि शृणु मे वचः अभिषेकसमारम्भो राघवस्योपकल्पितः अनेनैवाभिषेकेन भरतो मेऽभिषिच्यताम् यो द्वितीयो वरो देव दत्तप्रीतेन मे त्वया तदा दैवासुरे युद्धे तस्य कालोऽयमागतः नवपञ्च च वर्षाणि दण्डकारण्यमाश्रितः
चीराज न जटाधारी रामो भवतु तापसः। भरतो भजता मध्य यव्वराज्यम अकंटकम् एष मे परमः कामो दत्तमेव वरम वृणे अद्य चैव हि पश्येयं प्रयान्तं राघवं वनम्। स राजराजो भव सत्यसंगरः कुलञ्च शीलञ्च हि रक्ष जन्म च परत्र वासे हि वदन्त्यनुत्तमं तपोधना सत्यवचो हितं ऋणाम्। स राजराजो भव सत्यसंगरः कुलञ्च शीलञ्च हि रक्ष जन्म च परत्र वासे हि वदन्त्यनुत्तमं तपोधना सत्यवचो हितं ऋणाम्। इत्यार्षे श्रीमद्रामायणे वाल्मीकीयादिकाव्ययोध्याकाण्डे एकादशः सर्गः। आपदामवहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। धर्मात्मा सत्यसन्धश्च रामो दासरथिर्यदि पौरुषे च प्रतिद्वन्द्वः शरैनं जिहिरावणिम्। ओम श्री रघुनंदन परब्रह्मणे नमः। ओम अस्मद्गुरुभ्यो नमः। जय श्रीमन्नारायण।